ओम देवीं वायुमन्यं देवास्तां स्वरूपाः स्वावदन्ते धनं वेदमु जन्नुहानाने धर्वा कस्मान् कुसुमकैतो ध्रुवं देवाय वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवं इन्द्र चाग्नि च राष्ट्रं धारयतां ध्रुवं ध्रुवेण अविशा अयं च ब्रह्मणस्पतिः प्रणो देवी सरस्वती वाजे निर्वाजदेवते धीनाम मित्रयवतु अयं मुहूर्तः सुमुहूर्तस्तु अयं मुहूर्तः सुमुहूर्तस्तु यशोवरा रूपाभ्यां यादेवी सर्वमंगलाः त्रयोसं आत्मं सर्वतो हे मंगलं नामशेषा येषेषा मुदशेषा पराभवः एषा बिन्दे रस्यामृते यत्वादिनान्तरः आवदावद हस्तानं नाकारं सर्वसंगतं भवकादिनां श्रीरामं भूय भूय नमाम्यहं सर्वमंगल मांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायण नमोस्तुते श्री लक्ष्मी नारायणाभ्यां नमः उमा महेश्वराभ्यां नमः वाणी हिरण्यगर्भाभ्यां नमः सखी गोविंदाभ्यां नमः अरुण देवस्ताभ्यां नमः श्री सीतारामाभ्यां नमः गुरु चंद्रारविंदाभ्यां नमः सर्वेभ्यो नमः निवेद्यां नमः ఇక్కడ అక్కడ వేసండి అయం ముహూర్తః సుముహూర్తః ప్రాణానాం